श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। बाबू निधि पहला श्लोक। श्रीभगवानुवाच जोर से कमर सीधी। वेद स वेदवित् अधश्चोध्वं प्रसिता रस्य शाखा गुणप्रविद्धा विषय प्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते। अरे जोर से कमर सीधी है। न चान्तिर्न सतं चार्येण च सम्प्रतिष्ठा अर्थमेनं सुविरूढमूला बोल। संगशस्त्रेण दिनेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणी निर्मानमोहादितसङ्गदोषाः द्वन्द्वैर्निरुक्ता सुखदुःखसंज्ञे तत्सर्वमूढापतमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः मनः सहस्राणि इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युक्तमतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रम चक्षुः दर्शनं च रसनं घ्राणमेव च। कमर सीधी रख के जोर से। अधिष्ठाय मनश्चायम् विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो
नैनं पश्यन्त्यचेतसः पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं ब्रह्मविषय यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि रामाविश्य च भूतानि धारयामहमोजसा धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः उष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः सर्वस्य प्राणापानसमायुक्तः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं निजसन्निविष्टो सर्वस्य चाहं निजसन्निविष्टो मत्तः स्मृतिज्ञानमुपोहनं च मत्तः स्मृतिर्ज्ञानमुपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषो लोके पुरुषौ लोके द्वाविमौ पुरुषो लोके क्षरश्चाक्षर क्षरक्षाक्षर एव च महापुरुषस्त्वन्यः क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषोत्तमः परमात्मेतु दार्ढ्यः जोर सा यो लोकत्रय यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य विवर्त्य व्यय ईश्वरः यस्मात् क्षरमतीतो है यस्मात् क्षरमतीतो है मक्षरादपि चोत्तमः अक्षरादपि चोत्तमः अतोऽस्मिन् लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो यो मामेवम सम्मूढो जानाति पुरुषोत्तमम् जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् स सर्वविद् भजति माम् सर्वभावेन भारत सर्वभावेन भारत इति गुह्यतमं शास्त्र इति गुह्यतमं शास्त्र मिदमुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम 15ोऽध्यायः श्रीमन्नारायणार्पणमस्तु।